अस्मद्गुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अथ श्रीरामानुजप्रपत्तिस्तोत्रम्। श्रीकान्तदिव्यपदपङ्कजसक्तचेत्तः श्रीकारिसूनुचरणाम्बुजभृङ्गराजः श्रीवत्सचिह्नगुरुमानसराजहंसः रामानुजार्यचरणौ शरणं प्रपद्ये। नाथार्ययामुनमुनीन्द्रकृपाकटाक्षः संलब्धबोधसकलश्रुतिमौलिवेद्यः पूर्णार्यवर्यकरुणार्पितमन्त्ररत्नः रामानुजार्यचरणौ शरणं प्रपद्ये। श्रीरङ्गशेषगिरिवारणशैलनाथः पादारविन्दपरमानुभवैकशीलः वेदान्तयुग्मविशदीकरणैकधुर्यः रामानुजार्यचरणौ शरणं प्रपद्ये। दिल्लीशनीतमुपनीय तदीयकन्यां सम्माननेन पुनरर्पितयादवाद्रौ सम्पत्कुमारमभिषेक्तवतस्तवेमौ रामानुजार्यचरणौ शरणं प्रपद्ये। तुण्डीरभूमिपतिसत्कृतशङ्खचक्रे शेषाचलाधिपतये किल ते वितीर्य लोकैकनाथ गुरुभावमुपेयुषस्ते रामानुजार्यचरणौ शरणं प्रपद्ये। काञ्चीभवः कतिपये समयेन दृष्टः कालेन दृष्टिपथमेत्य पुनर्जनानां मूको जगाद भवतः फणिराजभावं रामानुजार्यचरणौ शरणं प्रपद्ये। बाह्यान् कुदृष्टिनिवहानपि सन्निरस्य द्वैतं विशिष्टमखिलं श्रुतिमौलिवेद्यम् निर्धार्य सात्विकजनाय निदर्शयन्तौ रामानुजार्यचरणौ शरणं प्रपद्ये। श्रीभाष्यनामकमिदं भवदीयभाष्यम् श्रीभाष्यकार इति ते भुवने प्रथा स्यात् इत्यादरेण किल सादरया स्तुतौ ते रामानुजार्यचरणौ शरणं प्रपद्ये। भक्तिप्रपत्तिरपि वो यदि दुष्करेस्तो रामानुजार्यचरणौ शरणं भजध्वम् इत्याश्रितान् प्रतिपुरावरदोपदिष्टौ रामानुजार्यचरणौ शरणं प्रपद्ये। त्वत्पादसेवनवशादधुना गुरूणां मुक्तिः करे स्थितवती तु पुरा गुरूणां मूर्धान्वयादिति वदन्ति विशुद्धभावाः रामानुजार्यचरणौ शरणं प्रपद्ये। आर्यैश्चतुष्कयुतसप्ततिपीठसंस्थैः संसेवितो विमलसंयमि सप्तशत्या अन्यैस्तदीयनिवहैरनुभाव्यमानौ रामानुजार्यचरणौ शरणं प्रपद्ये। रामानुजार्यरमणीयगुणाभिराम रागादिदुर्गमगुरो यतिसार्वभौम सत्त्वप्रधानशरणागतवत्सलस्त्वं
रामानुजार्य चरणौ शरणं प्रपद्ये रामानुजार्य रमणीय गुणाभिराम रागादिदुर्गम गुरो यति सार्वभौम सत्त्वप्रधान शरणागत वत्सलस्त्वं रामानुजार्य चरणौ शरणं प्रपद्ये।